नमस्कार मित्रों, मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। मित्रों, मेरे चैनल पे यदि आप पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे कि गुरुजनों का विशिष्ट व्याख्यान, शास्त्रों का पंक्तिशः अध्ययन का वीडियो जैसे ही हम अपलोड करें वो तत्क्षण आपको नोटिफिकेशन के रूप में प्राप्त हो जाए। अपने इष्ट मित्रों को भी वीडियो शेयर करें जो संस्कृत अनुरागी हैं, जो विश्वविद्यालय महाविद्यालय के जो छात्र हैं, उन सबको, जो प्रतियोगी छात्र हैं, सबको इस अधिक से अधिक लोगों के पास लाभ मिले। मित्रों, आज के जो विशिष्ट वक्ता हैं, उस विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल की तरफ से, अपने पूरी टीम की तरफ से उनका हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए मित्रों, हम चलते हैं एक विशिष्ट व्याख्यान की तरफ। धन्यवाद मित्रों। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। अद्य संस्कृतसौर्यम् इति लाइव पटले मदीयं व्याख्यानं सुनिश्चितं वर्तते। तत्र मम व्याख्यानस्य विषयः कौण्डभट्टाभिमत स्फोट तत्त्वमीमांसा इति। अस्मिन् पटले समागतानां सर्वेषां विद्वज्जनानां शास्त्र संरक्षण तत्पराणां विदुषां स्वागतम् अहं व्याहरामि। तत्र व्याकरणशास्त्रे स्फोटस्य महती चर्चा विद्यते। स्फोटपदार्थः कः? तत्रापि स्फोटपदार्थनिरूपणप्रसङ्गे अनेके आचार्याः स्वीयं मतम् उपस्थापयन्ति। भगवान् भर्तृहरिः स्फोटस्य किमपि नूतनं सिद्धान्तम् उपस्थापयति। तत्रापि नागेशः स्फोटस्य भिन्नं मतम् उपस्थापयति। तेषु आचार्येषु सत्सु कौण्डभट्टः किमपि विशिष्टं मतम् उपस्थापयितुं तत्र उपक्रमते। तत्र एतन्निरूपणप्रसङ्गे सर्वप्रथमम् अहं बोधयितुम् इच्छामि यत् कौण्डभट्टेन व्याकरणदर्शनग्रन्थेषु भूषणसारनामकः ग्रन्थः तैः विरचितः। भूषणसारग्रन्थेषु स्फोटस्य अन्तिमे प्रकरणे चर्चा तैः कृता। धात्वर्थम् आरभ्य स्फोटस्य निरूपणेन तैः तस्य ग्रन्थस्य समाप्तिर्विहिता। तत्र किमर्थं वैयाकरणैः स्फोटः अङ्गीक्रियते? यतोहि एतस्मिन् विचारे यदा स्वकीयां दृष्टिं निक्षिपामः तदा एवमेव आगच्छति यत् वाचकः शब्दः कः अस्ति। यतोहि यदि रामः इत्याकारकः शब्दः वर्तते, सुबन्तशब्दः, तत्रापि सुबन्ते शब्दे भागद्वयम्, एकः भागः प्रकृतिभागः, अपरश्च प्रत्ययभागः। तर्हि यदि प्रकृतिभागः रामशब्दः, तत्रापि भागद्वयं, कश्चन धातुः कश्चन प्रत्ययः। तत्र रामधातुः क्रीडार्थकः, घञ् प्रत्ययः अधिकरणार्थकः। एतद्धिया तत्र रामशब्दः प्रकृतिप्रत्ययं धातु प्रत्ययेन रामशब्दः निष्पद्यते। तत्र रामशब्दस्य यदा प्रातिपदिकसंज्ञा अस्माभिः अनुष्ठीयते तदा प्रथमम् इदं ज्ञेयं यत् कस्य प्रातिपदिकसंज्ञा भवति। तदा आगच्छति मनसि यत् कस्यचित् बोधकस्य वाचकस्य शब्दस्य प्रातिपदिकसंज्ञा भवति।
वृत्तिमतः शब्दस्य प्रातिपदिक संज्ञा भवति। यदि बोधकस्य वाचकस्य वा प्रातिपदिक संज्ञा भवति तर्हि बोधकः कः वर्तते? राम इत्यत्र रेफः बोधकः, तदुत्तरवर्ती आकारः, तदुत्तरवर्ती मकारः, तदुत्तरवर्ती अकारः इति चतुर्षु वर्ण समुदायेषु कः बोधकः? यदि सर्वेषां वर्णानां बोधकत्वं तर्हि एकेन वर्णेन सर्वेषाम् एकेन वर्णेन अभीष्टार्थस्य प्रतीते सत्वात् अन्येषां वर्णानां नैरर्थक्यम् आगमिष्यति। किंच यदि यः वर्णः आदौ प्रथमक्षणे अस्माभिः उच्चार्यते सः वर्णः द्वितीयक्षणे तिष्ठति, तृतीयक्षणे स एव वर्णः विनश्यति, तर्हि वर्णानां क्रमशः आसु विनाशित्वात् तृतीयक्षणमात्रं स्थायित्वात् वर्णसमुदायः भवितुं नार्हति। तर्हि कस्य अर्थवतः शब्दस्य प्रातिपदिक संज्ञा अनुष्ठेया इति प्रश्नः व्याकरण संप्रदाये आगच्छति। तस्मात् अवश्यम् एवं भूतः कश्चित् शब्दविशेषः वैयाकरणैः अङ्गीकर्तव्यः यत् कश्चन नित्यः अर्थबोधकश्च, न तावत् वर्ण अनित्यानां वर्णसमुदायानां कश्चन एवं भूतः शब्दः नाङ्गीकर्तव्यः। नित्यः शब्दः अर्थबोधकः सर्वेषु क्षणेषु स्थायी इति धिया तत्र स्फोटः अङ्गीक्रियते। तस्मादेव अर्थवत् सूत्रस्य सार्थक्यम् आगच्छति। अन्यथा वर्णानां तृतीयक्षणे विनाशित्वात् कश्चन समुदायः नागच्छेत्, कश्चन समुदायः न तिष्ठेत्। एतावता कस्यचित् समुदायस्य अर्थवतः समुदायस्य भावात् प्रातिपदिक संज्ञा न स्यात्। अतः प्रातिपदिक संज्ञा विधायकम् अर्थवद धातुर प्रत्यय प्रातिपदिकम् इत्याकारकं सूत्रं सर्वथा निरर्थकं स्यात्। अतः तत्सूत्रारंभ सामर्थ्यादेव अस्माभिः अनुमीयते यद् भगवान् पाणिनिः अस्फोटम् अंगीकरोति, अन्यथा कथं सूत्रं तेन विरचितं स्यात्। स च स्फोटः कः इति। तर्हि अस्फोट विषये कौण्डभट्टेन किमुक्तं? यतो हि मम व्याख्यान विषयः कौण्डभट्टाभिमत स्फोट तत्व विमर्शः। कौण्डभट्टः सर्वप्रथमम् अन्तिमे प्रकरणे स्फोट निरूपण प्रसंगे कौण्डभट्टः आदौ प्रतिजानाति यत् सिद्धांत निष्कर्षम् आह इति प्रतिज्ञावाक्यं कौण्डभट्टेन उक्तम्। सिद्धांत निष्कर्षमाह। तर्हि सिद्धांत निष्कर्षः कः? तर्हि सिद्धांत निष्कर्षः इदानीं वक्ष्यमाणः। वक्ष्यमाणं सिद्धांत निष्कर्षं मनसि कृत्य कौण्डभट्टः आदौ प्रतिजानीते सिद्धांत निष्कर्षम् आह वाक्यस्फोटोति निष्कर्षः तिष्ठतीति मतस्थितिः इति सर्वप्रथमम् इयं कारिका कौण्डभट्टेन स्फोट प्रकरणे निगदिता। स्फोटस्य क्रमे वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः। तर्हि वाक्यस्फोटः अतिनिष्कर्षः। वाक्यस्फोटः व्याकरण संप्रदाये अत्यन्तं सिद्धान्तभूतः अतिनिष्कर्षः। अर्थात् वाक्यस्यैव अखण्डत्वं, वाक्यस्यैव वाचकत्वं, व्यवहार दिशा वाक्यस्यैव प्राधान्यं, वाक्यस्फोटो ही मुख्यः, तेनैव निराकांक्ष अर्थ प्रतीतेः जनकत्वात् इति नागेशेनापि प्रतिज्ञातम्। तादृशं प्रतिज्ञावाक्यमेव अंगीकृत्य भर्तृहरिणा इयं कारिका प्रोक्ता वाक्यस्फोटोति निष्कर्षः निष्कर्षे तिष्ठतीति मतस्थितिः। तर्हि वाक्यस्फोटस्य मुख्यत्वं, वाक्यस्फोटस्य प्राधान्यं व्यवहार बलात्, व्यवस्था बलात्,
सर्वैः वैयाकरणैः मुख्यत्वं वाक्यस्फोटस्य उररीकृतं। तर्हि वाक्यस्फोटोति निष्कर्षे इति कारिकायाः व्याख्यावसरे इदम् अवश्यं विज्ञेयं, यदि वाक्यस्फोटः सर्वतोभावेन अतिनिष्कर्षः सिद्धान्तभूतः तर्हि अन्येऽपि स्फोटाः भवेयुः। यदि अन्ये स्फोटाः न स्युः तर्हि तेषु मध्ये वाक्यस्फोटः अतिनिष्कर्षः इति कथनं सर्वथा संगतं न स्यात्, सर्वथा निरर्थकं स्यात्। तर्हि वाक्यस्फोटोति निष्कर्षे इति वाक्येन इदं सिद्धं भवति, यदि अन्येऽपि स्फोटाः सन्ति व्याकरणसम्प्रदाये, ते च स्फोटाः कियन्तः सन्ति, के सन्ति इति निरूपणप्रसङ्गे आदौ कौण्डभट्टेन उक्तम्। एतत् कारिका निरूपणप्रसङ्गे आदौ कौण्डभट्टेन उक्तं सर्वप्रथमं वर्णस्फोटः, तदनन्तरं पदस्फोटः, तदनन्तरं वाक्यस्फोटः, तदनन्तरं अखण्डपदस्फोटः, तदनन्तरं अखण्डवाक्यस्फोटः, तदनन्तरं वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटः। एतद्धिया तावद् अष्टौ स्फोटाः, अष्टसु स्फोटेषु सत्सु वाक्यस्फोटः अत्यन्तं निष्कर्षभूतः इति आगच्छति वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः। तर्हि यदि एते स्फोटाः सिद्धान्तसिद्धाः सन्ति, वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, तदनन्तरम् अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः, वर्णस्फोटे अखण्डवर्णस्फोटः नास्ति। कथमिति अखण्डत्वे वर्णस्फोटकथनमेव संगतं स्यात्। अतः वर्णस्फोटे स्फोटपदेन तत्र कश्चन पारिभाषिकः वर्णस्फोटः व्याकरणसिद्धान्ते व्याकरणसम्प्रदाये स्वीकृतो वर्तते, सिद्धान्तभूतः। केचन तथाभूताः आचार्याः वर्णस्फोटपदेन अकारः ककारः एवं तावत् कदाचित् प्रतिपादयन्ति, ते तथाभूतं व्याकरणसिद्धान्तम् अवगन्तुं नैव ते समर्था भवन्ति। कथं वर्णस्फोटपदेन अकारः इकारः एवं भूताः वर्णाः न तावत् स्वीकृताः सन्ति। वर्णस्फोटपदेन तत्र प्रकृतिस्फोटः, प्रत्ययस्फोटः इति वर्णस्फोटपदेन व्याकरणे पारिभाषिकः वर्णस्फोटः गृहीतो वर्तते। तर्हि वर्णस्फोटपदेन प्रकृतिस्फोटः, प्रत्ययस्फोटश्च। तर्हि यदि प्रकृतिस्फोटः, प्रत्ययस्फोटः, तर्हि स्फोटः इत्यस्य अर्थः काशिकाकारेण। काशिकाकारः भूषणसारस्य टीकाकारः। तैरुक्तं अस्फुटति अर्थः यस्माद् असौ स्फोटः, अर्थात् कश्चन वाचकः। तर्हि प्रकृतिरपि अर्थवाचिका, प्रत्ययोपि अर्थवाचकः। तर्हि प्रकृतिस्फोटः वर्णस्फोटपदेन, प्रत्ययस्फोटः वर्णस्फोटपदेन अत्र अङ्गीक्रियते। यदि कश्चन स्वातन्त्र्येण कश्चन वर्णः वाचकश्चेत् तदा पदस्फोटेन सह गतार्थः, तत्र वर्णस्फोटेन तस्य ग्रहणं नैव कर्तव्यः। यथा अकारः वासुदेवः, यदि स्वयं स्वातन्त्र्येण कश्चन अकारः अर्थं बोधयितुम् इदानीं समर्थो भवति, अर्थं बोधयितुं शक्नोति, कश्चन अकारः वासुदेवात्मकम् अर्थम् उपस्थापयितुं क्षमते, तदा सः अकारस्फोटः तावत् पदस्फोटेन गतार्थः, तत्र वर्णस्फोटेन तस्य ग्रहणं न कर्तव्यं। यतो हि वर्णस्फोटः पारिभाषिकः। स्वयमेव कौण्डभट्टः इदानीं परिभाषां करोति वर्णस्फोटस्य। यतो हि अष्टसु स्फोटेषु सत्सु आदौ प्राथम्येन वर्णस्फोटस्यैव चर्चा, वर्णस्फोटस्यैव निरूपणं तैः अभीतं। तर्हि यदि तेषु स्फोटेषु सत्सु वाक्यस्फोटः अतिनिष्कर्षः एवञ्च किञ्च अष्टौ स्फोटाः व्याकरणसिद्धान्तसिद्धाः, तदा कथं कौण्डभट्टः भर्तृहरिश्च एवं वदति वाक्यस्फोटोति निष्कर्षः तिष्ठतीति मतस्थितिः। वाक्यस्फोटः इति
वाक्यस्फोट इति कथनम अनर्थकम दुरर्थकं च इति कौण्डभट्टेन वाक्यद्वयम् उक्तम् अत्यन्तं तावत् समीचीनं तैरुक्तम्। यदि यदि तावत् अष्टौ स्फोटाः सिद्धान्तसिद्धाः तर्हि वाक्यग्रहणम् अनर्थकं दुरर्थकं च दुरर्थं वर्तते। तर्हि दुरर्थकम् अनर्थकम् इति पदद्वयम् उक्तं। कथम् अनर्थकं? यतोहि अष्टौ स्फोटाः स्वीकृताः। यदि वाक्यस्फोट कथनेन सर्वेषां व्यावृत्तिः सर्वेषां ग्रहणं नास्ति तर्हि वाक्यस्फोटोति निष्कर्षे इत्यत्र वाक्यस्फोट वाक्यग्रहणम् अनर्थकम् इति। किंच यदि वाक्यस्फोट कथनेनापि अन्येषां ग्रहणम् इष्टं तर्हि दूषितम् अर्थं विरुद्धम् अर्थं प्रतिपादयति, अतः दुरर्थकम्। तर्हि विरुद्धार्थ प्रतिपादकत्वेन वाक्यग्रहणस्य दुरर्थकत्वं, सर्वथा अव्यावर्तकत्वेन वाक्यग्रहणस्य अनर्थकम्। यतोहि कारिकायां वाक्यस्फोटोति निष्कर्षे इत्यत्र वाक्यस्य विशेषणत्वेन उपात्तं। विशेषणं तदेव सार्थकं यद् इतरव्यावर्तकं। तर्हि इतरं न व्यावर्तयति। वाक्यकथनेनापि पदस्फोटस्य अन्यस्यापि स्फोटस्य ग्रहणं चेत् तदा अव्यावर्तकत्वेन वाक्यग्रहणं कारिकायाम् अनर्थकं। किंच ग्रहणं चेत् तदा दुरर्थकं विरुद्धार्थकं। तर्हि किमर्थं वाक्यस्फोटोति निष्कर्षे इति कारिकायां वाक्यशब्दस्य ग्रहणम् इति आदौ तैः विचारितम्। एतस्मिन् विचारप्रसङ्गे तैरुक्तं यत् वाक्यस्फोटोति निष्कर्षे इति वाक्यशब्देन वाक्यविशेषणप्रदानेन अन्येषां स्वीकृतानां सर्वथा अंगीकृतानां स्फोटानां अवास्तविकत्वम् इति द्योतयितुं विशेषणं मया उपात्तम्। आहोषित भर्तृहरिणा उपात्तम्। यतोहि इयं कारिका भर्तृहरेः वर्तते। तर्हि वाक्यस्फोटोति निष्कर्षे इति कथनेन वाक्यं किं करोति? अन्येषां स्फोटानाम् अवास्तविकत्वं प्रतिपादयति। अन्ये स्फोटाः अवास्तविकाः, केवलं व्याकरण प्रक्रिया निर्वाहकाः। लोके तत्र तेन स्फोटेन तावद् कार्यं न प्रचलति। न केवलं लोके वर्णस्फोटेन कार्यं प्रचलति, न वा केवलेन पदस्फोटेन, न वा जातिस्फोटेन। अतः लोके सर्वथा कार्यं न प्रचलति। अतः अन्ये सर्वेपि स्फोटाः पंचस्फोटाः अन्ये सर्वे अवास्तविकाः वास्तविकाः नैव सन्ति इति द्योतयितुं कारिकायां भर्तृहरिणा कौण्डभट्टेन वा वाक्यम् इत्याकारकं विशेषणम् अत्र उपात्तम्। तत्र इदानीं वाक्यविशेषणस्य सार्थक्यानन्तरं तैरुक्तं सर्वप्रथमं प्रतिज्ञातं यत् व्याकरणसिद्धान्ते वर्णस्फोटपदेन किं किं ग्राह्यं। यतोहि वर्णः स्फोटः इत्यस्य अर्थः वाचकः। यदि वर्णवाचकः तर्हि अकारः इकारः उकारः ककारः एवं भूताः वर्णवाचकाश्चेत् तदा एते सर्वेपि यदि समुदायान्तर्गताः वर्णाः न भवन्ति, स्वातन्त्र्येण कुत्रचित् आगताः भवन्ति, तदा ते सर्वेपि पदस्फोटेन गतार्थाः भवन्ति। वर्णस्फोटस्य तावद् वर्णस्फोटः तावद् नैव अङ्गीकर्तव्यः। किन्तु अत्र वर्णस्फोटेन न तावद् अकारस्फोटः अकाररूपः वर्णः वाचकः इति अभिप्रेतः, अपि तु वर्णस्फोटपदेन प्रकृतिस्फोटः प्रत्ययस्फोटः इति सिद्धान्तसिद्धः। यतोहि प्रकृतिस्फोटः प्रत्ययस्फोटः न अस्माभिः अङ्गीक्रियते व्याकरणे, तर्हि व्याकरणस्य तावद् कथनं व्याकरणस्य चर्चैव तावत् निरर्थिका भविष्यति। यतोहि सम्पूर्णं व्यावहारिकं व्याकरणं तावत् सर्वथा प्रकृतिप्रत्ययम् आदाय एव प्रचलति। अतः वर्णस्फोटपदेन प्रकृतिस्फोटः प्रत्ययस्फोटः आदौ अङ्गीकर्तव्यः। एवं वर्णस्फोट विचार प्रसंगे तैरुक्तं साधु शब्दे अंतर्गताः बोधकाः न तु तत्स्मृताः इति कारिकायाः अर्थभागः वर्तते।
वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः साधु शब्दे अंतर्गता बोधका न तो तत्स्मृता बोधका। यदि साधु शब्दे अंतर्गता बोधका वाचका तरी साधु शब्दः कः वर्तते। साधु शब्दः रामः, साधु शब्दः पचति। तरी रामः पचति एवं भूताः साधवः शब्दाः सन्ति। यदि एवं भूताः सन्ति तरी राम शब्दे तत्र राम शब्दः यदि साधु शब्दः तर्हि साधु शब्दे अंतर्गताः के भवन्ति जे बोधकाः न तो तत्तद्स्मृताः बोधकाः। तर्हि साधु शब्द राम शब्दे अंतर्गताः रम धातुः। साधु शब्दः यः राम शब्दः तत्रापि अंतर्गतः घय प्रत्ययः। पचति इत्यत्र यः तिगन्तं साधु शब्द स्वरूपं वर्तते तत्र अंतर्गतः पच धातुः। एवंच तदंतर्गतः ति प्रत्ययः ते एते एव बोधकाः। तर्हि राम शब्दे रम धातुः वाचकः एवंच घय प्रत्ययः वाचकः एवंच रामः इत्यत्र राम इत्याकारकं सुप्रत्ययम् आदाय यदा विचारः क्रियते रामः इति साधु तदा राम शब्दः यः प्रकृतिभागः सः बोधकः वाचकः तत्रापि यः विसर्गः सः वाचकः। पचति इत्यत्र तीप बाति वाचकः विसर्गः वाचकः न तु तत्स्मृताः। विसर्गेण कस्य स्मरणं भवति स्थानिनः। तर्हि विसर्गद्वारा स्वादयास्माभिः स्मर्यन्ते। तर्हि स्वादीनां सु औजस इत्यादीनां वाचकत्वं नाभ्युपेयम्। एवंच तिप् शब्देन कस्य स्मरणं भवति लकारस्य। तर्हि लकाराणां तावद् वाचकत्वं स्थानीनां वाचकत्वं तावद् नैव अभ्युपेयम्। तर्हि एकं तावत् प्रकरणम् आगच्छति। साधु शब्दे अंतर्गताः बोधका न तु तत्स्मृताः बोधका। अत्र पक्षद्वयम् आगच्छति। एकः पक्षः स्थानिनां वाचकाः, अपरः पक्षः आदेशाः वाचकाः। तर्हि आदेशाः वाचकाः स्युः न वा स्युः, स्थानिनः वाचकाः स्युः न वा स्युः इति विप्रतिपत्तिः संशयः। तर्हि आदेशानां वाचकत्वं स्थानिनां वा वाचकत्वम् इति पक्षः आगच्छति। तर्हि आदेशानां वाचकत्वं वैयाकरणानां सिद्धान्तः। अतएव कथयति स्वयमेव कौण्डभट्टः तत्र न स्मृताः इति वैयाकरणानां स्थानिनां वाचकत्वं नैयायिकानाम्। अतः विधिकोटिः अन्येषां निषेधकोटिः वैयाकरणानाम्। अत्र कोटिद्वयं स्वयमेव ग्रंथकारः कथयति विधिकोटिः अन्येषां निषेधकोटिः वैयाकरणानां। तर्हि विधिकोटिः अन्येषाम् अर्थात स्थानिनः वाचकाः इति विधिकोटिः, अस्थानिनः न वाचकाः निषेधकोटिः। तर्हि अस्थानिनः वाचकाः लकारादयः वाचकाः तिवादयः न वाचकाः इति अन्येषां कोटिः। अन्येषाम् इत्यस्य अर्थः नैयायिकप्रभृतीनाम् अन्येषां दार्शनिकानाम् अयं सिद्धान्तः अस्थानिनः वाचकाः। किन्तु कौण्डभट्टः कथयति निषेधकोटिः अस्माकं वैयाकरणानां महाभाष्यकारादीनां निषेधकोटिः स्थानिनः न वाचकाः अपितु लोकप्रयुक्ताः तिवादयः विसर्गादयः वाचकाः इति तावद् व्यवस्थापयति। विसर्गः वर्णः वर्तते प्रत्ययः वर्तते सः प्रत्ययस्फोटः। तस्य विसर्गस्य प्रकृतिः रामिति सः प्रकृतिस्फोटः अयमेव वर्णस्फोटः। किंच पचति इत्यत्र यः तिप् भागः सः तावत् वर्णस्फोटः या प्रत्ययस्फोटः। किंच पच भागः प्रकृतिस्फोटः अयमेव वर्णस्फोटः। तर्हि साधु शब्दे पक्षद्वयं स्थानिनां वाचकत्वं न वा आदेशानां वाचकत्वं न वा। तर्हि स्थानिनां वाचकत्वं अन्येषाम् आदेशानां वाचकत्वम् अस्माकं वैयाकरणानां मतस्थितिः एवं भूता स्थितिः मतस्य वर्तते इति एतस्य कारिकायाः। किन्तु अत्र विचारः कर्तव्यः अस्थानिनः वाचकाः न भवन्तीति। अस्थानिनः न वाचकाः अपितु आदेशाः वाचकाः। तर्हि स्थानिनः वाचकाः यदि अन्येषाम् इदं मतं नैयायिकानाम् इदं मतं स्थानिनः वाचकाः तर्हि युक्तिः का वर्तते।
कया जुक्त्या स्थानीनां वाचकत्वं कया च जुक्त्या स्थानीनां न वाचकत्वं। निषेधकोटि यदि अस्माकं तर्हि जुक्तिः का वर्तते, यदि विधिकोटिः अन्येषां तर्हि तत्रापि जुक्तिः का वर्तते। तदा सर्वप्रथमं नैयायिकप्रभृतयः आचार्याः एवं भूतां जुक्तिं ददति यत् स्थानिनः वाचकाः कथमिति लाघवात्। तैरुक्तं तत्र लाघवं वर्तते इति। यतो हि आदेशाः अनेके भवन्ति, यथा लस्य स्थाने अष्टादश आदेशाः। तिप्तस्थीति सूत्रम् एते लादेशाः स्युः। यदि एते तिवादयः लादेशाः लस्य स्थाने आदेशाः तर्हि एकः सर्वेषाम् अष्टादश आदेशानाम् एकः एव स्थानी लकारः। तर्हि यदि स्थानिनी शक्ति अस्माभिः अङ्गीक्रियते, यदि स्थानी वाचकः इति अङ्गीक्रियते तर्हि लत्वमेव वाचकता उच्छेदकम्। एवञ्च तत्र केवले लकारे शक्तिः अभ्युपेया भवति। यदि आदेशाः वाचकाः तर्हि आदेशानां बहुत्वात् शक्तेः आनन्त्यापत्तिः। तिप् शक्तिः, तिव् इत्यत्र एका शक्तिः, तस् इत्यत्र अपरा शक्तिः। तर्हि शक्तेः वैविध्यमागमिष्यति। अतः लाघवमूलकं हेतुस्वरूपं प्रादर्शि नैयायिकैः लाघवम्। किन्तु कौण्डभट्टः नैयायिकमतं खण्डयितुम् इदानीम् उपक्रमते। तैरुच्यते स्थानिनः न वाचकाः यद्यपि लाघवं, किन्तु सर्वथा लाघवं सर्वथा ग्राह्यमेव इति युक्तं न भवति। सर्वथा ग्राह्यमिति सर्वथा उपयुक्तता नास्ति। कथं? तैरुक्तं व्यवस्थितेः व्यवहृतेः हेतुद्वयम्। अग्रे उक्तम् एतस्याः कारिकायानन्तरं नैयायिकमत खण्डन प्रसंगे तैरुक्तं व्यवस्थितेः व्यवहृते तद्धेतु न्यायतः आदेशाः वाचका न तु स्थानिनः। तर्हि तैरुच्यते व्यवस्थितेः। व्यवस्थिते इति पंचम्यन्तं। स्थानिनः न वाचकाः आदेशाः वाचका व्यवस्थितेः। व्यवस्थानुरोधात् आदेशाः वाचकाः न तु स्थानिनः इति व्यवस्थातः। अहं गुर्जर प्रान्ते कदाचित् अध्यापयन् आसम्। केनचित् विदुषा पृष्टं व्यवस्थिते अत्र व्यवस्था कीदृशी, का च व्यवस्था, यया व्यवस्थया आदेशाः वाचका भवन्ति स्थानिना वाचका न सिद्ध्यन्ति। तर्हि व्यवस्था इदानीं प्रमाणैः अर्थपरीक्षणं व्यवस्था। मया उक्तं प्रमाणैः अर्थपरीक्षणं व्यवस्था। दर्पणकारेणापि एतत् प्रतिपादितं मया कुत्रचित् दृष्टं पश्चात् यत् प्रमाणैः पदार्थपरीक्षणमेव व्यवस्था। प्रमाणैः पदार्थपरीक्षणम् अत्र कीदृशम्? अत्र वर्तते यत् व्यवस्था ईदृशी वर्तते। प्रमाणैः अर्थपरीक्षणं क्रियते। पचति इत्यत्र यदि लकारः अर्थस्य प्रत्यायकः भवेत् तर्हि तिवादीनां प्रयोगाभावेपि कदाचित् लकारेण अर्थबोधः स्यात्। किन्तु कश्चनपि जनः, पामरोपि जनः, कश्चनपि विद्वान् भूला इति कथनेन लकारेण न कमपि अर्थं बोधयति। भूतीति कथनेन ती शब्देन सर्वत्र अर्थं बोधयति। नहीं, यदि ला भूला इति लकारेण अर्थस्य सर्वथा बोधः स्यात् तदा अयं बोधः लोके प्रसिद्धः नास्ति। अतः अर्थबोधस्य या यत् परीक्षणं वर्तते तत्परीक्षणं तावत् आदेशेषु अस्माभिः परिकल्पते। अतः आदेशाः एव वाचका भवन्ति इति व्यवस्थायाः वर्णनं बहुत्र अत्र कृतमस्ति।
द्वितीय हेतु व्यवहृते व्यवहारः आदेशावाचकाः व्यवहारात् लोकव्यवहारात् लोकव्यवहारे पचतीति प्रयोगः इति व्यवहारे आगच्छति पचला पचलट एवं प्रयोगः नागच्छति रामसु इति व्यवहारः लोके न दृश्यते यदि स्थानिनां वाचकत्वं स्यात् तर्हि कदाचित् रामसु इति व्यवहारः स्यात् तर्हि लोके स्थानिनः न दृश्यन्ते केवलम् आदेशाः दृश्यन्ते अतः व्यवहारात् लोकव्यवहारबलात् आदेशानां वाचकत्वम् अंगीक्रियते अतः आदेशस्फोटः एव वर्णस्फोटः किंच यदि स्थानिनां वाचकत्वम् अंगीक्रियते तदा एधानचक्रे एकं पदम् आगच्छति एधानचक्रे एधानचक्रे इत्यत्र एध पदोत्तर एध धातुत्तर तत्र कश्चन स्थानी नास्ति यदि स्थानी नास्ति तदा कथमत्र कालस्य बोधः स्यात् लिट् लकारः न श्रूयते आमः परस्य लिट् लुक् स्यात् तर्हि अत्र लिट् स्थानिनः लुक् अस्ति अतः अभावरूपेण लुका तर्हि कथम अर्थबोधः स्यात् एधाम इति पदेन उपस्थापिता या क्रिया तस्याः चक्रे इत्यनेन उपस्थापिता या क्रिया अनयोः परस्परम अभेदेन सामान्य विशेषात्मकेन अभेदेन बोधा कथम स्यात् अतः तत्र स्थानिनः प्रयोगाभावेपि तत्र बोधा भवति अतः एतादृशी व्यवस्था वर्तते अतः व्यवस्थातः अस्माभिः कल्पते आदेशा एव वाचका किंच ब्रह्मीति प्रयोगः ब्रह्म दधि एवं भूताः अनेके प्रयोगाः भवन्ति ब्रह्म इत्यत्र प्रत्ययः न श्रूयते स्थानी न श्रूयते प्रत्ययः न श्रूयते तर्हि कथमत्र बोधः स्यात् तर्हि अवश्यम् एवं एतत् सिद्धान्तेन सावत् सर्वथा परिकल्पनीयं भवति यत् आदेशाः एव वाचकाः न तु स्थानिनः तर्हि वर्णस्फोट निरूपण प्रसंगे तृतीयः हेतुः दत्तः कौण्डभट्टेन तद्धेतु न्यायतः व्यवस्थिते व्यवहृते तद्धेतु न्यायतः आदेशानां वाचकत्वं सुतरां सिद्धम् एतेन वर्णस्फोटस्य सिद्धि तर्हि तद्धेतु न्यायतः तेनैव हेतुना कार्यसिद्धिस्ते तदा किं तेन इति तद्धेतु न्याय इत्यस्य आकारः तद्धेतुश्चासौ न्यायः तद्धेतु न्यायः तेन तद्धेतु न्यायेन तस्मात् वा तद्धेतु न्यायता एकेन हेतुना कार्यं प्रचलेत चेत तदा हेत्वन्तरं नैव अभ्युपेयम् इति तद्धेतु न्यायस्य स्वरूपम् यदि आदेशेनैव सर्वत्र कार्यनिर्वाहः स्यात् तर्हि स्थानी कल्पना केवलं काल्पनिकम् अंगीकार्यं वास्तविकत्वं नैव अंगीकार्यं बोधनाय तत्र हेतुद्वयं नाङ्गीकार्यं स्थानिनः अपि बोधे हेतुः स्यात् स्थानीय बोधस्य हेतुः स्यात् किंच आदेशोऽपि बोधस्य तर्हि एकेन कार्यं प्रचलेत् तदा हेत्वन्तरं नैव अंगीकार्यम् एकेन तेन हेतुना एतेन तेन कार्यं चेत् स्यात् किन् अन्येन हेतुना इति लाघव मूलकः अयं न्यायः तद्धेतु न्यायः अतः तद्धेतु न्यायेन व्यवस्थातः व्यवहारतश्च लाघवाच्च लोकव्यवहाराच्च तर्हि आदेशानां सुतरां वाचकत्वम् अंगीकृतं कौण्डभट्टेन प्राचीनैः वैयाकरणैः एतद्दिशा अष्टसु स्फोटेषु वर्णस्फोटः तैः सिद्धान्तितः वर्णस्फोट प्रसंगे अग्रे क्रमशः कौण्डभट्टः एवमपि तावद् अग्रे खण्डयति यत् प्रकृत्यन्तर्गताः वर्णाः न वाचकाः प्रत्यान्तर्गताश्च वर्णाः नैव वाचकाः इति धिया तर्हि
प्रकृतिस्फोटः प्रत्ययस्फोटः एव अङ्गीकृतः। स्वातन्त्र्येण कुत्रचित् वर्णस्य प्रयोगश्चेत् तदा पदस्फोटेन गतार्थत्वम् इत्यत्रापि अग्रे निरूपितम्। तदनन्तरं वर्णस्फोटं व्यवस्थाप्य पदस्फोटस्य अग्रे चर्चा कृता, वाक्यस्फोटस्यापि चर्चा कृता, किंच अखंड पदस्फोट अखंड वाक्यस्फोटस्यापि चर्चा कृता। एतत् सर्वं निरूप्य तत्र ब्रह्मपुच्छ प्रतिपादन द्वारा अस्फोटस्य ब्रह्मरूपित्वं ब्रह्मस्वरूपत्वं प्रतिपाद्य अस्फोटस्य चर्चा समाप्ता विद्यते। इदानीं केवलं भूमिका मात्रेण स्फोटस्य भूमिका मात्रेण मया तत्र उपस्थापनं कृतं। मन्येऽहम् अग्रे कदाचित् स्फोट विषये पदस्फोट विषये अन्येषु स्फोटेषु विषये यदि कदाचित् चर्चायाः अवसरः अस्माभिः प्राप्स्यते तर्हि अवश्यं वैशद्येन व्याख्यानं भविष्यतीति न कश्चन संशयः इत्येव उक्त्वा धन्यवादं संयोजक महोदयेभ्यः धन्यवादं प्रदाय धन्यवादं दत्वा च अहम् अत्रैव विरमामि। धन्यवादाः, नमस्काराः।